वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमसुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। हे गुण समुद्र भगवान चरक, क्या चंद्रमा के समान आपके गुणों का वर्णन करने में देव गुरु बृहस्पति के समान बुद्धिमान भी समर्थ हो सकता है? भला प्रलय काल के तूफानी पवन से उछलते भयानक मगरमच्छ आदि से क्षुब्ध महासमुद्र को कोई मानव अपनी भुजाओं से तैर कर पार कर सकता है? असंभव। असंभव है इस चरक को एक जन्म में समझ पाना। असंभव है इस द्वादश सहस्त्री संहिता को एक जन्म में समझ पाना। लेकिन रुधि तिष्ठति संहिता, यदि इस संहिता को हृदय में रख दिया जाए, इस भगवान चरक को, इस ब्यूटीफुल सॉफ्टवेयर को हार्ट में इंस्टॉल कर दिया जाए, तो हमें चरक की अनकही बातें समझ में आने लग जाती है। जो श्लोक हमारे काम के हैं वो श्लोक हमें अपने आप दिखने लग जाते हैं, चरक संहिता में भी और हमारे पेशेंट्स में भी। तो आइए इस तरीके से रूबरू होते हैं जो इस ज्ञान के मार्ग को खोलता है, जो इस असीम समंदर को पार करने की शक्ति हम में लाता है, हमारी प्रज्ञा को विशुद्ध बनाता है। और ये मार्ग है पारायण का। आज से हम चिकित्सा स्थान की शुरुआत करने जा रहे हैं। आज हम रसायन अध्याय देखेंगे। तो आइए शुरुआत करते हैं आतुर रक्षा सूत्र के साथ। कृत्यानां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तदनुमन्यताम्। नागा पिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याघ्नन्तु तान् सदा। पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तु निवासाश्च पान्तु त्वान्ते नमस्कृतः। पान्तु त्वान्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वाः सर्वे च सागराः। अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन् ते पर्जन्या अभिरक्षतु। प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षुः सूर्यदिशश्रोत्रे चन्द्रमा पातु ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वाप्यायन्त्यापो रोमाणि ओषधयस्तथा। आकाशं खानिते पान्तु देहं तव वसुन्धरा वैश्वानरशिरः विष्णुस्तव पराक्रमं। पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवौ एता देहे विशेषेण तव नित्या हि देवताः एतस्त्वां सततं पान्तु दीर्घमायुरवाप्नुहि। स्वस्ति ते भगवान् ब्रह्मा स्वस्ति देवाश्च कुर्वतां स्वस्ति अग्निश्चैव वायुश्च स्वस्ति देवास इन्द्रगाः। पितामह कृता रक्षा स्वस्ति आयुर्वर्धतां तव ईतयस्ते प्रशाम्यन्तु सदा भवगतव्यथाः इति स्वाहा। एतैः वेदात्मकैर्मन्त्रैः कृत्या व्याधिविनाशनैः मयैव कृतरक्षस्त्वं दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। चिकित्सास्थानं प्रथमोऽध्यायः रसायन अध्याये प्रथमः पादः अथातो अभयामलकीयं रसायन पादं व्याख्यास्यामः इति अस्माः भगवान् आत्रेय। चिकित्सितं व्याधिहरं पथ्यं साधनमौषधं प्रायश्चित्तं प्रशमनं प्रकृतिस्थापनं हितं। विद्याद् भेषजनं मानि भेषजं द्विविधं च तत् स्वस्थस्य ऊर्जस्करं किञ्चित् किञ्चित् अर्थस्य रोगनुत्। अभेषजं च द्विविधं बाधनं सानुबाधनं स्वस्थस्य ऊर्जस्करं यत्तु तद्वृश्यं तद्रसायनं। प्रायेण रोगाणां द्वितीयं प्रशमे मतं प्रायशब्दो विशेषार्थो हि उभयं हि उभयार्थकृत्। दीर्घमायुस्मृतिं मेधाम् आरोग्यं तरुणं वयाः प्रभावर्णस्वर औदार्यं देह इन्द्रियबलं परं वाक्सिद्धिं प्रणतिं कान्तिं लभते नारसायनात्। लाभोपायो हि शस्तानां रसादीनां रसायनम् अपत्यसन्तानकरं यत् सद्या सम्प्रहर्षणं। वाजेवातिबलो येन यात्यै प्रतिहता स्त्रियाः भवत्यतिप्रिया स्त्रीणां येन उपचीयते। जीर्यतोऽप्यक्षयं शुक्रं फलवद्देन दृश्यते प्रभूतशाखा शाखीव येन चैत्यो यथा महान्। भवत्यर्चो बहुमतः प्रजानां सुबहुप्रजाः सन्तानमूलं येन इह प्रेत्य च अन्त्यमश्नुते। यशश्रियं बलं पुष्टिं वाजीकरणमेव तत्। स्वस्थस्य ऊर्जस्करं त्वत् एतद्विविधं प्रोक्तमौषधं
यद्व्याधिनिर्घातकरं वक्ष्यते तच्चिकित्सिते चिकित्सतार्थ एतावान् विकाराणां यदौषधं रसायनविधिश्चाग्रे वाजीकरणमेव च अभेषजमिति ज्ञेयं विपरीतं यदौषधात् तदसेव्यं निषेव्यन्तु प्रवक्ष्यामि यदौषधं रसायनानां द्विविधं प्रयोगं ऋषयो विदुः कुटिप्रावेशिकं चैव वातात्तपिकमेव च कुटिप्रावेशिकस्यादौ विधिः समुपदेक्ष्यते नृपवैद्यद्विजातीनां साधूनां पुण्यकर्मणां निवासे निर्भयेशस्ते प्राप्योपकरणे पुरे दिशि पूर्वोत्तरस्याञ्च सुभूमौ कारयेत् कुटिम् विस्तारोत्सेदसम्पन्नां त्रिगर्भां सूक्ष्मालोचनां घनभित्तिं ऋतुसुखां सुस्पष्टां मनसा प्रियां शब्दादीनां शस्तानाम् आगम्यां स्त्रीविवर्जिताम् इष्टोपकरणोपेतं सज्जवैद्योषधिद्विजाम् अथोदगयने शुक्ले तिथि नक्षत्र पूजिते मुहूर्तकरणोपेते प्रशस्ते कृतवापणाः धृतिस्मृतिबलं कृत्वा श्रद्धधाना समाहिताः विधूयमानसान् दोषान् मैत्रीं भूतेषु चिन्तयन् देवता पूजयित्वा अग्ने द्विजातिं प्रदक्षिणं देवगो ब्राह्मणान् कृत्वा ततस्तां प्रविशेत् कुटिं तस्यां संशोधनैः शुद्धाः सुखी जातबला पुनः रसायनं प्रयुञ्जीत तत्प्रवक्ष्यामि शोधनम् हरितकीनां चूर्णानि सैन्धव अमलके गुडं वचाबिडङ्गं रजनीं पिप्पली विश्वभेषजं पिबेद उष्णाम्बुनां चन्तु स्नेहस्वेदोपपादिताः तेन शुद्धशरीराय कृतसंसर्जनाय च त्रिरात्रं यावकं दद्यात् पञ्चाहं वापि सर्पिषा सप्ताहं वा पुराणस्य यावत् शुद्धेस्तु वर्चसाः शुद्धकोष्ठं तु तन्यात्वा रसायनमुपाचरेत् वयप्रकृतिसात्म्यज्ञो यौगिकं यस्य यद्भवेत् हरितकीं पञ्चरसाम् उष्णम् अलवणां शिवां दोषाणुरोमणि लघ्वीं विद्यादीपनपाचनीम् आयुष्यां पौष्टिकीं धन्यां वयसस्थापनी परां सर्वरोगप्रशमनी बुद्धि इन्द्रियबलप्रदां कुष्ठं गुल्मम् उदावर्तन् शोषं पाण्ड्वामयं मदम् अर्षांसि ग्रहणी दोषन् पुराणं विषमज्वरं हृद्रोगं सशिरोरोगम् अतिसारम् अरोचकं कासं प्रमेहमनाहं प्लीहानम् उदरं नवम् कफप्रसेकं वैश्वर्यं वैवर्ण्यं कामलां कृमिन् श्वयथुं तमकं छर्दिं क्लैब्यम् अङ्गावसादनं स्रोतो विबन्धान् विविधान् प्रलेपं हृदयोरसोः स्मृतिबुद्धिप्रमोहेञ्च जयेत् शीघ्रं हरितकी अजीर्णिनो वृक्षभुजाः स्त्रीमद्य विषकर्षिताः सेवेत्नाभयो आमेते शुतृष्णोष्णार्दिताश्रये तान् गुणांस्तानि कर्माणि विद्यात् अमलकीष्वपि यानि उक्तानि हरितक्या वीर्यस्य तु विपर्ययाः अतश्च अमृतकल्पानि विद्यात् कर्मभिरीदृशैः हरितकीनां शस्यानि भिषक् अमलकस्य च ओषधीनां पराभूमिर्हिमवान् शैलसत्तमाः तस्मात् फलानि तज्जानि ग्राहयेता कालजानितु आपूर्णरसवीर्याणि काले काले यथाविधि आदित्यपवनच्छाया सलिलप्रीणितानि च यान्यजग्धान्यपूतीनि निर्वन्यानगदानि च तेषां प्रयोगं वक्ष्यामि फलानां कर्म चोत्तमम् पञ्चानां पञ्चमूलानां भागान् दशफलोन्मितां हरितकी सहस्रेञ्च त्रिगुणामलकं नवं विदारिगन्धां बृहतीं पृश्निपर्णिनिदैतिकां विद्यात् विदारिगन्धाद्यं श्वदंष्ट्रा पञ्चमं गणं बिल्वग्निमन्तशौनाकं काश्मर्यम् अथ पाटलां पुनर्नवां शूर्पपर्ण्यौ बलाम् एरण्डमेव च जीवकर्षभकौमेदां जीवन्तीं स शतावरीं शरेक्षुदर्भकाशानां शालीनां मूलमेव च इत्येषां पञ्चमूलानां पञ्चानाम् उपकल्पयेत् भागान् यथोक्तांस्तत्सर्वं साध्यं दशगुणे अम्भसि दशभागावशेषं तु पूतन्तं ग्राहयेद्रसं हरितकिश्रताः सर्वाः सर्वाण्यमलकानि च तानि सर्वाणि अनस्थीनि फलान्यापोथ्यकूर्षणैः विनीय तस्मित् निर्यूहे चूर्णानिमानि दापयेत् मण्डूकपर्ण्या पिप्पल्याः शङ्खपुष्प्या प्लवस्य च मुस्तानां सबिडङ्गानां चन्दन आगुर्णोस्तथा मधुकस्य हरिद्राया बचाया कनकस्य च भागांशतुष्फलान् कृत्वा सूक्ष्म एलायस्त्वचस्तथा सीतोपलासहस्रञ्च चूर्णितं तुलयाधिकं तैलस्य द्वाणकं तत्र दद्यात् त्रीणि च सर्पिषाः साध्यम् औदुम्बरे पात्रे तत्सर्वं मृदुनाग्निना ज्ञात्वा लेह्यमदग्धञ्च शीतं शौद्रेण संसृजेत् क्षोद्रप्रमाणं स्नेहार्थं तत्सर्वं घृतभाजने तिष्ठेत् सम्मूर्छितं तस्य मात्रां काले प्रयोजयेत् यान उपरुन्ध्यात् आहारम् एकं मात्राजरां प्रति
षष्टिकः पयसा चात्र जीर्णे भोजनमिष्यते वैखानसा वालखिल्यास्तथा चन्ने तपोधनः रसायनमिदं प्राश्य बभूवुरमितायुषाः मुक्त्वा जीर्णं वपुश्च अग्र्यम् अवापुस्तरुणं वयः वीततन्द्राक्लमश्वासा नीरातङ्का समाहितः मेधास्मृतिबलोपेताश्चिररात्रं तपोधनः ब्राह्मं तपो ब्रह्मचर्यं चेरुश्चात्यन्तनिष्ठयाः रसायनम् इदं ब्राह्मम् आयुष्कामा प्रयोजयेत् दीर्घम् आयुर्वयश्च अग्रं कामांश्चेष्टान् समश्नुते इति ब्राह्मरसायनं यथोक्तगुणान् अमलकानां सहस्रं पिष्टस्वेदनविधिना पयस्य उष्मणा सुस्विन्नम् अनातपशुष्कम् अनस्ति चूर्णयेत् तद् अमलक सहस्रस्वरस परिपीतं स्थिरा पुनर्नवा जीवन्ति नागबला ब्रह्मसुवर्चला मण्डूकपर्णी शतावरी शंखपुष्पी पिप्पली वचा बिडंग स्वयं गुप्ता अमृता चंदन अगुरु मधुक मधुक पुष्पोत्पल पद्म मालती युवती युथिका चूर्ण अष्टभाग संयुक्तं पुनः नागबला सहस्र पलस्वरस परिपीतम् अनातपशुष्कं द्विगुणित सर्पिषा क्षोद्र सर्पिषा वा शूद्रगुणाकृतिं कृत्वा शुचौ दृढे घृतभाविते कुंभे भस्मराशेरधाः स्थापयेत् अन्तर्भूमेः पक्षकृतरक्षाविधानम् अथर्ववेदविदा पक्षात्ते च उद्धृत्य कनकरजत ताम्रप्रवाल कालायस चूर्ण अष्टभाग संयुक्तम् अर्धकर्षवृद्धया यथोक्तेन विधिना प्रातः प्रयुञ्जमानो अग्निबलम् अभिसमीक्ष्य जीर्णे च षष्टिकं पयसा स सर्पिष्कम् उपसेवमानो यथोक्तान् गुणान् समश्नुत इति भवन्ति च अत्र इदं रसायनं ब्राह्मं महर्षि गणसेवितं भवत्यरोगी दीर्घायु प्रयुञ्जानो महाबलाः कान्तप्रजानां सिद्धार्थश्चन्द्रादित्यसमुद्धृतैः श्रुतं धारयते सत्त्वम् अर्षं चस्य प्रवर्तते धरणिधरसारश्रवायुना समविक्रमाः स भवत्यविषं चस्य गात्रे सम्पद्यते विषम् इति द्वितीयं ब्राह्मरसायनम् बिल्वाग्निमन्थ शोणाकाः काश्मर्य पाटलिर्बला पर्ण्यश्च तस्या पिप्पल्याः श्वदंष्टा बृहती द्वयं शृङ्गितामलकी द्राक्षा जीवन्ती पुष्करागुरु अभया चामृतारुद्धिर्जीवक रशबकौषटी मुस्तं पुनर्नवा मेधा शैला चन्दनमुत्पलं विदारी वृषमूलानि काकोली काकनासिका येषां फलोन्मितान् भागात् शतान् अमलकस्य च पञ्चदद्यात् एकध्यं जलद्रोणे विपाचयेत् ज्ञात्वा गतरसानि एतानि औषधान्यत्तं रसं तच्चामलकसमुद्धृत्य निष्कुलं तैलसर्पिषोः फलद्वादशके भृष्ट्वा दत्त्वा च अर्धतुलाम्भिषक् मत्स्यण्डिकाया पूताया लेहवत्साधु साधयेत् षट्फलं मधुनश्च अत्र सिद्धशीते प्रदापयेत् चतुष्फलं तु गाक्षिर्याः पिप्पली द्विफलं तथा फलमेकं निदध्यात् च त्वग् एलापत्रकेशरात् इति अयं च वनप्राशाः परमोक्तो रसायनः कासश्वासहरश्चैव विशेषेण उपदिश्यते क्षीणक्षतानां वृद्धानां बालानां च अङ्गवर्धनाः स्वरक्षयम् उरोरोगं हृद्रोगं वातशोणितं पिपासां मूत्रशुक्रस्थान् दोषांश अपि अपकर्षति अस्य मात्रां प्रयुञ्जीत योपरुन्ध्यान्न भोजनम् अस्य प्रयोगाश्च वनः सुवृद्धो भूत पुनर्युवा मेधां स्मृतिं कान्तिमनामयत्वं आयु प्रकर्षं बलमिन्द्रियाणां स्त्रीषु प्रहर्षं परमग्निवृद्धिं वर्णप्रसादं पवनानुलोम्यं रसायनस्यस्य नरप्रयोगात् लभते जीर्णोऽपि कुटीप्रवेशात् जराकृतं रूपमापास्य सर्वं बिभर्ति रूपं नवयौवनस्य इति च वनप्राशः अथ अमलक हरितकी नामामलक विभीतकानां हरितकी विभीतक अनामामलक हरितकी विभीतकानां वा पलाशत्वक वनद्धानां मृदा बलिप्तानां कुकुलस्विन्नानां अकुलकानां फलसहस्रम् उलुखले सम्पोथ्य दधि घृत मधु पललतैल शर्करा संयुक्तं भक्षयेद् नन्न भुग्ययोक्तेन विधिना तस्यान्ते यवाग्वादिभिः प्रत्यवस्थापनम् अभ्यंग उत्सादनं सर्पिषा यवचूर्णैश्च अयं च रसायन प्रयोग प्रकर्षो द्विस्तावद् अग्निबलम् अभिसमीक्ष प्रतिभोजनं युषेण पयसा वा षष्टिकः स सर्पिषकः अतः परं यथा सुखविहारः कामवक्षः स्यात् अनेन प्रयोगेण ऋषयः पुनर्युवतं वापुर् बभूवुश्च अनेक वर्ष शतजीविनो निर्विकाराः परं शरीर बुद्धि इंद्रिय बल
समुदिताश्च एरुश्चात्यन्तनिष्ठायाः तपः इति चातुर्थ अमलक रसायनम। हरितक्य अमलक बिभीतक पंचमूल निर्यूहे पिप्पली मधुक मधुक काकोली क्षीर काकोली आत्मगुप्ता जीवकर्षभक क्षीर शुक्ला कल्क संप्रयुक्तेन विदारी स्वरसेन क्षीराष्टगुण संप्रयुक्तेन च सर्पिषः कुंभं साधयित्वा प्रयुञ्जमानो अग्निबल समां मात्रां जीर्णे च क्षीरक सर्पिभ्यो शालीं षष्टिक उष्णोदक अनुपादकमश्न जरा व्याधि पापाभिचार व्यपगत भया शरीरेन्द्रिय बुद्धिबलम अतुलम उपलभ्या प्रतिहत सर्वारंभा परम आयुरन वाप्नुयात् इति पंचमो हरितकी योगः। हरितक्या अमलक बिभीतक हरिद्रा स्थिरा बला विडंग अमृत वल्ली विश्व भेषज मधुक पिप्पली सोमवल्क सिद्धेन क्षीर सर्पिषा मधुशर्कराभ्याम अपि च सन्नियामल लकस्वरस शत परिपीतम आमलक चूर्णम अयश्चूर्ण चतुर्भाग संप्रयुक्तम पाणी तलमात्रम प्रातः प्राशो यथोक्तेन विधिना सायं मुद्गयूषेण पयसा वा सर्पिषकं शाली षष्टिकान्नमश्नीयात्। त्रिवर्ष प्रयोगाद् अस्य वर्षशतम् अजरं वयस्तिष्ठति श्रुतम अवतिष्ठते सर्वामयः प्रशाम्यन्ति विषम अविषम भवति गात्रे गात्रम अश्मवत् स्थिति भवति अदृश्यो भूतानां भवति भवन्ति चात्र। यथा अमराणाम् अमृतं यथा भोगवतां सुधा तथा भवत् महर्षीणां रसायन विधिपुरा न जरां न च दौर्बल्यं नातुर्यं निधनं न च जग्मुर्वर्षसहस्राणि रसायन परास्पुरा न केवलं दीर्घमिहायुरश्नुते रसायनं यो विधिवद्निषेवते गतिं सतदेवार्षिनिषेवितां शुभां प्रपद्यते ब्रह्म तथेति चक्षयम्। तत्र श्लोकः अभय अमलकी यस्मिन् षड्योगाः परिकीर्तिताः रसायनानां सिद्धानाम् आयुहि अनुवर्तते इति अग्निवेशकृते तन्त्रे चरकप्रति संस्कृते चिकित्सास्थाने रसायनाध्याये अभय अमलकीयो नाम रसायनपादाः प्रथमः रसायनाध्याये द्वितीयः पादः अथातः प्राणकाम्यं रसायनपादं व्याख्यास्यामः इति अस्माः भगवानात्रेयः। प्राणकामः शुश्रूष ध्वमिदित मुच्यमान मृतमिवा परमदित सुत हितकरम अचिंत्याद भूत प्रभावम आयुष्यम आरोग्यकरम वयसा स्थापनम निद्रा तंद्रा श्रमक्लम आलस्य दौर्बल्य अपहरम मलिन कफ पित्त साम्यकरम स्थैर्यकर करम अवबद्ध मांस रमंतर अग्निसंदूक्षणम प्रभावर्ण स्वर उत्तमकरम रसायन विधानम अनेन च्यवनादयो महर्षयः पुनर्युवत्वम आपूर्णारीणां चेष्टतमा बुभुर्वः स्थिर सम सुविभक्त मांसः सुसंवत् स्थिर शरीरः सुप्रसन्न बल वर्णेन्द्रियः सर्वात्रा प्रतिहत पराक्रमः क्लेश सहास्त्र सर्वे शरीर दोषा भवन्ति ग्राम्य आहाराद अम्ल लवण कटुक क्षार शुष्क शाक मांस तिल पलल पिष्टान्न भोजिनां विरूढन नवशूक शमीधान्य विरुद्ध असात्म्य वृक्ष शाहराभिष्य निंद भोजिनां क्लिन्न गुरुपूति पर्यूषित भोजिनां विषम अध्यशन प्रायाणां दिवास्वप्न स्त्रीमध्य नित्यायां विषम अतिमात्र व्यायाम संशोभित शरीराणां भय क्रोध शोक लोभ मोह आयास बहुलानां अतो निमित्तं हि शिथिली भवन्ति मांसानि विमुच्यन्ते सन्धयाः विधय्यते रक्तं विश्वन्दते च अनल्पं मेधः न सन्धीयते अस्तिषु मज्जा शुक्रन्न प्रवर्तते क्षयम् उपैति ओजः स एवं भूतो ग्लायति सीदति निद्रा तन्द्रा आलस्यस्यम् अनवितो निरुत्साहः श्वसति असमर्थचेष्टानां शारीर मानसीनां नष्टस्मृति बुद्धिच्छायो रोगाणाम् अधिष्ठानभूतो न सर्वम् आयुरवाप्नोति तस्मादेतान् दोषान् अपेक्षमाणः सर्वान् वायोः उक्तान् हितान् पास्याहार विहारान् रसायनानि प्रयोक्तम् अर्हति इति युक्त्वा भगवान् पुनर्वसु आत्रेयः उवाच अमलकानां सुभूमिजानां कालजानम् उपहत गन्धवर्ण रसानाम् अपूर्ण रस प्रमाण वीर्याणां स्वरसेन पुनर्नवा कल्कपाद संप्रयुक्तेन सर्पिषः साधयेत् आडकं
अतः परम विदारी स्वरसेन जीवन्ति कल्क संप्रयुक्तेन अतः परम चतुर्गुणेन पैसा बलातिबला कषायेन शतावरी कल्क संयुक्तेन अनेन क्रमेण एकैकं शतपाकं सहस्रपाकं वा शर्कराक्षोदर चतुर्भाग संप्रयुक्तं सौवर्णे राजते मार्तिके वा शुचौ दृढे घृतभा विभिते कुंभे स्थापयेत् तद्यथोक्तेन विधिना यथा अग्नि प्रातः प्रातः प्रयोजयेत् जीर्णे च क्षीरसर्पिभ्यां शाली षष्टिकम् अश्नुयात् अस्य प्रयोगात् वर्षशतं वयोजरं तिष्ठति श्रुतम् अवतिष्ठते सर्वम् आमया प्रशाम्यन्ति अप्रतिहतगतिः स्त्रीषु अपत्यवान् भवति इति भवतश्च अत्र बृहच्छरीरं गिरिसारसारं स्थिरेन्द्रियं च तिबलेन्द्रियं च अदृश्यमनैरेऽतीकान्तरूपं प्रशस्ति पूजा सुखचित्तभाक् च बलं महद्वर्णविशुद्धिरज्ञा स्वरो घनौघस्तिनितानुकारी भवत्यपत्यं विपुलं स्थिरं च समश्नतो योगम् इमं नरस्य इति अमलकघृतम् अमलकसहस्रं पिप्पलिसहस्रसंप्रयुक्तं पलाशतरुणक्षार उदक उत्तरोत्तरं तिष्ठेत् तद् अनुगत क्षार उदक आतपशुष्कम् अनस्ति चूर्णीकृतं चतुर्गुणाभ्यां मधुसर्पिभ्यां सन्नीय शर्कराचूर्ण चतुर्भाग संप्रयुक्तं घृतभाजनस्थं षण्मासान् स्थापयेत् अन्तर्भूमेः तस्य उत्तरकालम् अग्निबलसमां मात्रां खादेत् पौर्वाहिका प्रयोगो न अपराह्निकः सात्म्य अपेक्षाश्च आहार विधिः अस्य प्रयोगात् वर्षशतम् अजरं वयस्तिष्ठति इति समानं पूर्वेण इति अमलक अवलेहः अमलकचूर्णाढ एकविंशतिर् अत्रम् आमलकस्वरसपरिपीतं मधुघृताढकाभ्यां द्वाभ्याम् एकीकृतम् अष्टभागपिप्पलिकं शर्कराचूर्ण चतुर्भागसंप्रयुक्तं घृतभाजनस्थं प्रावृषि भस्मराशौ निदध्यात् तद्वर्षान्ते सात्म्यपथ्याशि प्रयोजयेत् अस्य प्रयोगात् वर्षशतम् अजरम् आयुस्तिष्ठति इति समानं पूर्वेण इति आमलकचूर्णम् विडङ्गतण्डुलचूर्णानाम् अढकम् पिप्पलितण्डुलानाम् अध्यर्धाढकं सीतोपलायाः सर्पिस्तैलम् अध्वाढकैः षड्भिरे एकीकृतं घृतभाजनस्थं प्रावृषि भस्मराशावैति सर्वं समानं पूर्वेण यावदाशिः इति विडङ्गावलेहः यथोक्तगुणानाम् अमलकानां सहस्रम् आर्द्र पलाशद्रोण्यां सपिधानायां बाष्पम् अनुद्वमन्त्यमारण्य गोमया अग्नि अभिरूपस्वेदयेत् तानि सुस्विन्न शीतानि उद्धृतकुलकानि उपोत्थ्याढकेन पिप्पलिचूर्णानाम् आढकेन च विडङ्गतण्डुलचूर्णानाम् अर्धेढेन चाढकेन शर्कराया द्वाभ्याम् आढकाभ्यां तैलस्य मधुनः सर्पिशस्त्र संयोज्य शुचौ दृढे घृतभाविते कुम्भे स्थापयेत् एक विंशतिरात्रम् अत्र ऊर्ध्वं प्रयोगः अस्य प्रयोगात् वर्षशतम् अचराम् आयुस्तिष्ठति इति समानं पूर्वम् इति अमलक अवलेहो पराः धन्वणी कुशास्तीर्णे स्निग्धकृष्ण मधुरमृत्तिके सुवर्णवर्णमृत्तिके वा व्यपगत विषश्वापद वनसलिल अग्निदोषे कर्षण वल्मीक श्मशान चैत्य उषर आवासथ वर्जिते देशे यथ ऋतु सुख पवन सलिलादित्य सेविते जातानि उपहतानि अढ्यारूढ अन्य बलानि अजीर्णानि अधिगत वीर्याणि शीर्ण पुराण पर्णानि असंजातान्यपानानि तपसि तपस्ये वा मासे शुचि प्रयतः कृतदेव अर्चनः स्वस्ति वाचयित्वा द्विजातिं चले सुमुहूर्ते नागबलामूलान्य उद्धरेत् तेषां सुप्रक्षालितानां त्वक्पिण्ड माम्रं मात्रम् अक्षमात्रं वा श्लक्ष्णपिष्टम् आलोड्य पयसा प्रातः प्रयोजयेत् चूर्णीकृतानि वा पिबेत् पयसा मधुसर्पिभ्यां वा संयोज्य भक्षयेत् जीर्णे च क्षीरसर्पिभ्यां शालिषष्टिकम् अश्नुयात् संवत्सरप्रयोगात् अस्य वर्षशतमजरं वयस्तिष्ठति इति समानं पूर्वेण इति नागबलारसायनम् बला अतिबला चंदन अगुरु धव तिनीश खदीर शिंशपा आसन स्वरसः पुनर्नवान्तश्च औषधयो दश नागबलया व्याख्याताः स्वरसानाम् अलाभे त्वयं स्वरसविधिः चूर्णानाम् आढकम्
उदकस्य अहोरात्र स्थितं मृदितपूतं स्वरसवत् प्रयोज्यम् भल्लातकानि उपहतानि अनामयान्य पूर्णरस प्रभाण्वीर्याणि पक्वजाम्बव प्रकाशानि शुचौ शुक्रे वा मासे संगृह्य यवपल्ले माशपल्ले वा निधापयेत् तानि चतुर्मांसस्थितानि सहस्ये वा मासे प्रयोक्तमारभ्येत् शीतस्निग्ध मधुर उपस्कृत शरीराः पूर्वं दशभल्लातकान्य उपोत्थ्य अष्टगुणेन अम्बसा साधु साधयेत् तेषां रसम अष्टभाग अवशेषं पूतं सपयस्कं पिबेत् स सर्पिषाम् अन्तर्मुखभागस्य तानि एकैक भल्लातक उत्कर्ष अपकर्षेण दशभल्लातकानि त्रिंशताः प्रयोज्यनि न अतः परमुत्कर्षः प्रयोग विधानेन सहस्रपर एव भल्लातक प्रयोगः जीर्णे च ससर्पिषा पश्यसा शालिषष्टि काषणम् उपचाराः प्रयोगान्ते च द्विस्तावत् पयसै एव उपचाराः तत्प्रयोगात् वर्षशतम् अजरं वयस्तिष्ठतीति समानं पूर्वेण इति भल्लातकक्षीरम् भल्लातकानां जर्जरीकृतानां पिष्टस्वेदनं पूरयित्वा भूभावकण्ठं निखातस्य स्नेहमावितस्य दृढस्य उपरि कुम्भस्य आरोप्योऽङ्कोपेनाधिपिधाय कृष्णमृत्तिका विलिप्तं गोमय अग्निभिरुपस्वेदयेत् तेषां यः स्वरसाः कुम्भं प्रपद्येत् तम् अष्टभागं मधु सम्प्रयुक्तं द्विगुणघृतमद्यात् तत्प्रयोगात् वर्षशतं जरं वयस्तिष्ठतीति समानं पूर्वेण इति भल्लातकक्षोद्रेण भल्लातकतैलपात्रं सपयस्कं मधुकेन कल्केन अक्षमात्रेण शतपाकं कुर्यादिति समानं पूर्वेण इति भल्लातकतैलम् भल्लातकसर्पिः भल्लातकशिरं भल्लातकशोधरं गुड भल्लातकं भल्लातकयूषः भल्लातकतैलं भल्लातकपललं भल्लातकसक्तवाः भल्लातकलवणं भल्लातकतर्पणम् इति भल्लातकविधानम् उक्तं भवति। भवन्ति च अत्र भल्लातकानि तीक्ष्णानि पाकिन्यग्निसमानि च भवन्त्यमृतकल्पानि प्रयुक्तानि यथाविधि एते दशविधास्त्वेषां प्रयोगाः परिकीर्तिताः रोगप्रकृतिसात्म्यस्तान् प्रयोगान् प्रकल्पयित् कफजोनसो रोगोऽस्ति न विबन्धोऽस्ति कश्चन यं न भल्लातकं हन्यात् शीघ्रं मेधाग्निवर्धनम् इति भल्लातकविधिः प्राणकामा पुरा जीर्णाश्च यवनाद्यामहर्षयः रसायनैः शिवैः एतैः बभूवर अमितायुषाः ब्राह्मं तपो ब्रह्मचर्यम् अध्यात्मध्यानमेव च दीर्घायुषो यथा कामं संवृत्य त्रिदिवं गताः तस्मादायुप्रकर्षार्थं प्राणकामैः सुखार्थिभिः रसायनविधिसेव्यो विधिवत्सु समाहितैः तत्र श्लोकः रसायनानां संयोगाः सिद्धा भूतहितैषिणा निर्दिष्टा प्राणकामी ये सप्तत्रिंशत् महर्षिणा इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सास्थाने रसायन अध्याये प्राणकामियो नाम रसायनपादो द्वितीयः रसायनाध्याये तृतीयः पादः अथातः करप्रचितीयं रसायनपादं व्याख्यास्यामः इति स्मः भगवान् आत्रेयः करप्रचितानां यथोक्त गुणानाम् अमलक अनामृद्धात् अस्थनां शुष्कचूर्णितानां पुनर्माघे फाल्गुने वा मासे निसप्तकृत्वः स्वरसपरिपीतानां पुनः शुष्कचूर्णीकृतानाम् अढकम् एकं ग्राहयेत् अथ जीवण्यानां बृहणीयानां स्तन्यजननानां शुक्रजननानां वयस्थापनानां षड्विरेचनशताश्रितीय उक्तानाम् औषधगणानां चन्दन अगरु धव तिनिश खदिर शिंशप असनसाराणां चाणुषः कृतानां अभया विभीतक पिप्पली बचा चौव्य चित्रक विडंगानां च समस्तानाम् अढकम् एकं दशगुणेन अम्बसा साधयेत् तस्मिन् आढक अवशेषे रसे सुपुते तानि अमलकचूर्णानि दत्त्वा गोमय अग्निभिर्वंशवित् लशरतेजना अग्निभिर्वा साधयेद्यावत् पणयाद्रसस्य तम अनुपदग्धम् उपयुत्याय सीषु पात्रीष्वस्तीर्यशोषयेत् सुशुष्कं तत् कृष्णाजिनस्य उपरि
दृषदि श्लक्ष्णपिष्टमयः स्थाल्यां निधापयेत् सम्यक् तच्चूर्णमयश्चूर्ण अष्टभागसम्प्रयुक्तं मधुसर्पिभ्याम् अग्निबलम् अभिसमीक्ष्य प्रयोजयेत् इति। भवन्ति चात्र एतद्रसायनं पूर्वं वसिष्ठाः काश्यपोऽङ्गिराः जमदग्निर्भरद्वाजो भृगुरन्ये च द्विविधाः प्रयुज्य प्रायता मुक्ताः श्रमव्याधिजराभयात् यावत् एतत् सन्तपस्ते पुस्तत् प्रभावात्मः बलाः इदं रसायनं चक्रे ब्रह्मा वार्षसहस्रिकं जराव्याधिप्रशमनं बुद्धि इन्द्रियबलप्रदम् इति अमलकायसं ब्रह्मरसायनं तपसा ब्रह्मचर्येण ध्यानेन प्रशमेन च रसायनविधानेन कालयुक्तेन च आयुषा स्थिता महर्षया पूर्वं नहि किञ्चित् रसायनं ग्राम्य अनाम्यकार्याणां सिद्ध्यत्य प्रयत आत्मनां संवत्सरं पयोवृत्तिर्गवां मध्ये वसेत् सदा सावित्री मनसा ध्यायन् ब्रह्मचारी यतेन्द्रियः संवत्सरान्ते पौषीं वा माघीं वा फाल्गुनी तिथिं त्रयोहोशवासी शुक्लस्य प्रविश्यामलकीनवनं बृहत्फलाढ्यम् आरुह्य द्रुमं शाखागतं फलं गृहीत्वा पाणिना तिष्ठेत् जपन् ब्रह्मामृतागमात् तदा ह्यवश्यम् अमृतं वसत्यामलके क्षणं शर्करा मधुकल्पानि स्नेहवन्ती मृदूनि च भवन्त्यमृतसंयोगात् तानि यावन्ति भक्षयेत् जीवेत् वर्षसहस्राणि तावन्ति अगत्यौनवाः सौहित्यमेषां गत्वा तु भवत्यमरसन्निभाः स्वयं चस्योपतिष्ठन्ते श्रीवेदा वाक्चरूपिणी इति केवल अमलकरसायनम् त्रिफलायारसे मूत्रे गवां क्षारे च लवणे क्रमेण चैङ्गुतिक्षारे किंशुक्षार एव च तीक्ष्णा आयासस्य पत्राणि वन्यवर्णानि साधयेत् चतुरङ्गुलिदीर्घाणि तिल उत्सेतनूनि च ज्ञात्वा तान्यञ्जनाभानि सूक्ष्मचूर्णानि कारयेत् तानि चूर्णानि मधुना रसेन अमलकस्य च युक्तानि लेहवत् कुम्भे स्थितानि घृतभाविते संवत्सरं निधेयानि यवपल्ले तथैव च दद्यादालोडनं मासे सर्वत्र आलोड्यन् बुधाः संवत्सरात्ते तस्य प्रयोगो मधुसर्पिषा प्रातः प्रातर्बलापेक्षि सात्म्यं जीर्णे च भेषजं भोजनम् एष एव च लोहानां प्रयोगाः सम्प्रकीर्तिताः नाभिर्घातेन च आतङ्कैर्जरया न च मृत्युना सदृशः स्याद्गजप्राणः सदा च अतिबलेन्द्रियः धीमान् यशस्वी वाक्सिद्धिः श्रुतधारी महाधनाः भवेत् समां प्रयुञ्जानो नरो लोहरसायनम् अनेन एव विधानेन हेमंश्ररजतस्य च आयुप्रकर्षकृत्सिद्धाः प्रयोगाः सर्वरोगनुत् इति लोहादिरसायनम् ऐन्द्री मत्स्याख्यको ब्राह्मी वचा ब्रह्म सुवर्चला पिप्पल्यो लवणं हेम शङ्खपुष्पी विषं घृतम् येषां त्रियवकान् भागान् हेम सर्पिर्वशेर्विना द्वौ यवौ तत्र हेमंस्तु तिलं दद्यात् विषस्य च सर्पिशस्त्र फलं दद्यात् एकद्यं प्रयोजयेत् घृतप्रभूतं सक्षोदरं जीर्णे च अन्नं प्रशस्यते जराव्याधिप्रशमनं स्मृतिमेधाकरं परम् आयुष्यं पौष्टिकं धन्यं स्वरवर्णप्रसादनं परम् ओजस्करं चेतत् सिद्धम् इन्द्रं रसायनं नयेन प्रसहते कृत्यान् न अलक्ष्मीर्न विषन्नरुक् श्वित्रं सकुष्टं जठराणि गुल्मा प्लीहा पुराणो विषमज्वराश्च मेधा स्मृतिज्ञान अहराश्च रोगाः शाम्यन्तनेनातिबलाश्च वाताः मण्डूकपर्ण्या स्वरसा प्रयोज्या क्षीरेण यष्टी मधुकस्य चूर्णं रसो गुरुच्चास्तु समूलपुष्पाः कल्कः प्रयोज्या खलु शङ्खपुष्पयाः आयुप्रधानान्यमयनाशनानि बलाग्निवर्णस्वरवर्धनानि मेध्यानि वैचैतानि रसायनानि मेध्या विशेषेण च शङ्खपुष्पे पंचाष्टौ सप्तदश वा पिप्पलिर्मधुसर्पिषा रसायन गुणान्वेषी समामेकां प्रयोजयेत् त्रिस्त्रिस्त्रस्तु पूर्वाह्णे भुक्त्वा अग्रे भोजनस्य च पिप्पल्याः किंशुकक्षारभाविता घृतवर्जिता प्रयोज्या मधुसम्मिश्राः रसायनगुणैर्निशा रसायनगुणैषिणा जेतुं कासंक्षयं शोषं श्वासं हिक्कां गलामयान् हर्षांसि ग्रहणि दोषं पाण्डुतां विषमज्वरं वैस्मर्यं पीनसंशोभं गुल्मं वातबलासकम्
इति पिप्पलिरसायनं क्रमवृद्ध्या दशाहानि दशपैपीलिकं निदं वर्धयेत् पैसा सारदं तथैवापनयेत् पुनः जीर्णे जीर्णित भुञ्जीत षष्टिकं क्षीरसर्पिषा पिप्पलीनां सहस्रस्य प्रयोगोऽयं रसायनं पिष्टास्ताबलिभिः सेव्या श्रुता मध्यबलेर्नः चूर्णीकृता रस्वबलैर्योज्या दोषा मयान् प्रति दशपैप्पिलिका श्रेष्ठो मध्यमा षट्परकीर्तिताः प्रयोगो यस्त्रिपर्यन्ताः स कनीयान् स च अबलैः बृहणं स्वर्यम् आयुष्यं प्रियः उदरविनाशनं वयस्स्थापनं मेद्यं पिप्पलीनां रसायनं जरणान्ते अभयाम् एकां प्राग्भुक्ता द्वे विभीतके भुक्त्वा तु मधुसर्पिभ्यां चत्वार्य अमलकानि च प्रयोजयन् समामेकां त्रिफलाया रसायनं जीवेद्वर्षशतं पूर्णमजरा अव्याधिरेव च इति त्रिफलारसायनं त्रैफलान् आयसीं पात्रीं कल्केन आलेपयेत् नवां तम् अहोरात्रिकं लेपं पिबेत् शोधरदकाप्लुतां प्रभूतस्नेहम् अशनं जीर्णे तत्र प्रशस्यते अजरो अरुक् समाभ्यासात् जीवेत् च एव समाशतम् इति त्रिफलारसायनपरम् मधुकेन तु गाक्षीर्या पिप्पल्या क्षोधसर्पिषा त्रिफलासितया च पि युक्ता सिद्धं रसायनम् इति त्रिफलारसायनमपरम् सर्वलोहैः सुवर्णेन वचया मधुसर्पिषा बिडङ्गपिप्पलीभ्यां च त्रिफला लवणेन च संवत्सरप्रयोगेन मेधा स्मृति बलप्रदा भवन्त्यायुप्रदा धन्या जरारोगनिबर्हणि अनाम्लञ्च कषायञ्च कटुपाके शिलाजतु नात्युष्णशीतं धातुभ्यश्चतुर्भ्यस्तस्य सम्भवाः हेम्रश्च रजतता अम्राद्वरात् कृष्णाय सादपि रसायनं तद्विधिभिस्तद्वृश्यं तच्च रोगनुत् वातपित्तकफाश्चैव निर्यूहैस्तत्सुभावितं वीर्योत्कर्षं परं याति सर्वै एककषोऽपि प्रक्षिप्त उद्धृतम् अप्पेन पुनस्तत्प्रक्षिपेद्रसे कोष्णे सप्ताहमेतेन विधिना तस्य भावना पूर्वोक्तेन विधानेन लोहश्चूर्णीकृते हि सह तत्पीतं पयसा तद्याद्दीर्घमायुः सुखान्वितं जराव्याधिप्रशमनं देहदाढ्यकरं परं मेधास्मृतिकरं धन्यं क्षीराशि तत्प्रयोजयेत् प्रयोगः सप्तसप्ताहास्त्रयश्च एकैश्चरसप्तकाः निर्दिष्टस्त्रिविधस्तस्य परो मध्योऽवरस्तथा फलम् अर्धफलं कर्षो मात्रा तस्य त्रिधामता जातेर्विशेषन्सविधिं तस्य वक्ष्याम् अयतः परं हेमाद्याः सूर्यसन्तप्ताः स्रवन्ति गिरिधातवाः जत्वाभं मृदुमत्स्याच्चं यत्मलं तच्छिलाजतु मधुरश्च स तिक्तश्च जपापुष्पनिभश्चयाः कटुर्वाक्ये शीतश्च स सुवर्णस्य निस्त्रवाः रूप्यस्य कटुका श्वेता शीता स्वादु विपच्यते ताम्रस्य बाह्रीकण्ठावस्तिक्तोष्णाः पच्यते कटु यस्तु गुग्गुलु काभासी तिक्तको लवणान्विताः कटुर्विपाके शीतश्च सर्वश्रेष्ठाः स च आयसाः गोमूत्रगन्धयाः सर्वे सर्वकर्मसु यौगिकाः रसायनप्रयोगेषु पश्चिमस्तु विशेषिते यथाक्रमं वातपित्ते श्लेष्मपित्ते कफे त्रिषु विशेषता प्रशस्यन्ते मला हेमादिधातुजाः शिलाजतु प्रयोगेषु विदाहीनी गुरुणी च वर्जयेत् सर्वकालन्तु कुलत्थान् परिवर्जयेत् ते हि अत्यन्तविरुद्धत्वात् अशमनो भेदना परं लोके दृष्टात् तस्तेषां प्रयोगा प्रतिनिषिध्यते पयांसि तक्राणि रसासयूषास्तोयं समुद्रा विविधासकषायाः आलोडनार्थं गिरिजस्य शस्तस्येतेति प्रयोज्या प्रसमीक्ष्य कार्यं न सोऽस्ति रोगो भुवि साध्यरूपा शीला वयन्यन्न जयेत् प्रसह्य तत्कालयोग्यैर्विधिभिः प्रयुक्तं स्वस्थस्य चोजो विपुलान् ददाति इति शिलाजतुरसायनं तत्र श्लोकः करप्रचितिके पादे दशषट् च महर्षिणा रसायनानां सिद्धानां संयोगाः समुदाहृताः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सास्थाने रसायनम् अध्याये करप्रचितयो नाम रसायनपादस्तृतीयः
रसायन अध्याय चतुर्थः पादः अर्थात आयुर्वेद समुत्थानीयं रसायनपादं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। ऋषया खलु कदाचित् यायावराश्च ग्राम्य औषध्य आहाराः सन्ताः साम्पत्रिका मन्दचेष्टा न अति कल्याश्च प्रायेण बुभुवुः ते सर्वासम् इति कर्तव्यता नाम समर्थाः सन्तो ग्राम्यवासकृत आत्मदोषं मत्वा पूर्वनिवासम् अपगत ग्राम्यदोषं शिवं पुण्यम् उदारं मेध्यगम्यं सुकृतिभिर्गङ्गाप्रभवम् अमर गंध विकन वि गंध गंधर्व किन्नरा अनुचरी तमनेकर निचयम अचिंत्यात भूत प्रभावम ब्राह्मर्षि शिद्वचारणा अनुच्चरितं दिव्यातीर्थौषधि प्रभवम अति शरण्यम हिमवंतं मराधिपति गुप्तम जगमु भृगु वंकिरो अत्रि वसी पृष्ठशप अगस्त्य पुलस्त्यवामदे वासित गौतम प्रभृतयो महर्षयः तान् इद्राः सहस्रद्रकम् अमर गुरु ब्रवीत् स्वागतं व्रह्याविदां ज्ञानतपोधनानां ब्रह्मर्षीणाम् अस्ति ननु वो ग्लानिरप्रभावत्वं वैश्वर्यं वैवर्ण्यं च ग्राम्य वासकृतम् असुखं सुखान् अनुबन्धं च ग्राम्यो हि वासो मूलम् अशस्तानां तत्कृतः पुण्यकृद्भिरनुग्रहः प्रजानां स्वशरीरम् एव इक्षितुं कालः कालश्च अयम् आयुर्वेदोपदेशस्य बृहर्षीणाम् आत्मनः प्रजानां च अनुग्रहार्थम् आयुर्वेदम् अश्विनौ मह्यां प्रायच्छतं प्रज्ञापतिरश्विभ्यां प्रजापतये ब्रह्मा प्रजानाम् अल्पम् आयुर्जरा व्याधि बहुलम् असुखं सुखान् अनुबन्धम् अल्पत्वात् अल्पतपोदम नियम दान अध्ययन संचयम मत्वा पुण्यतमम् आयुः प्रकर्षकरं जराव्याधि प्रशमनम् ऊर्जस्करम् अमृतं शिवं शरण्यम् उदारं भवन्तो मत्तः श्रोतुम् अर्हताथोपधारयितुं प्रकाशयितुं च प्रजा अनुग्रहार्थम् आर्षं ब्रह्म च प्रतिमैत्रीं कारुण्यम् आत्मनश्च अनुत्तमं पुण्यमुदारं ब्राह्ममक्षयं कर्मेति तच्छ्रुत्वा विबुधपति वचनं ऋषयः सर्व एवामर वरमृग्भिस्तुष्टुवुः प्ररुष्ट्वाश्च तद्वचनम् अभिनन्दुश्च इति। अथ इन्द्रियस्तद् आयुर्वेदामृत ऋषिभिः संक्रमयो वाच एतत् सर्वम् अनुष्ठेयम् अयं च शिवः कालो रसायनानां दिव्य औषधयोः हिमवत् प्रभवाः प्राप्तवीर्याः तद् यथा ऐन्द्री ब्राह्मी पयस्या क्षीरपुष्पी श्रावणी महाश्रावणी शतावरी विदारी जीवन्ती पुनर्नवा नागबला स्थिरा वचा छत्रा अतिछत्रा मेधा महामेधा जीवनीयश्च अन्याः पयसा प्रयुक्ताः षण्मासात् परम आयुर्वयश्च तरुणम् अनामयत्वं स्वरवर्ण संपदम् उपचयं मेधां स्मृतिम् उत्तम बल मिष्टांश्च अपरान् भावान् अवहन्ति सिद्धाः ब्रह्म सुवर्चला नाम औषधिर्या हिरण्यक्षीरा पुष्कर सदृशपत्रा आदित्यपर्णी नाम औषधिर्या सूर्यकांता इति विज्ञायते सुवर्णक्षीरा सूर्यमण्डलाकार पुष्पा च नारीणाम् औषधिः अश्वबला इति विज्ञायते या बलवजसदृशपत्रा काष्ठगोधा नाम औषधिर्गोधाकारा सर्पाणाम् औषधिः सर्पाकारा सोमो नाम औषधिराजाः पंचदर्श पर्वांस सोम इव हीयते वर्धते च पद्मा नामौषधिः पद्माकारा पद्मरक्ता पंचगंधा च अग्निनाम औषधिः अजशृंगी इति विज्ञायते नीलानाम औषधिस्तु नीलक्षीरा
नीलपुष्पा लता प्रतान बहुलैति आसाम औषधीनां याम एव उपलभेत तस्याः स्वरस्य सौहित्यं गत्वा स्नेहभावितायाम् आर्द्र पलाशद्रोण्यां स पिधानायां दिग्वासाः शयित् तत्र प्रलीयते षण्मासेन पुनः संभवति तस्य अजम्पयाः प्रत्यवस्थापनं षण्मासेन देवतानुकारी भवति वयोर्वर्णस्वर आकृति बलप्रभाभिः स्वयं चास्य सर्ववाचोगतानि प्रादुर्भवन्ति दिव्यं चास्य चक्षुश्रोत्रे च भवति गतिर्योजनसहस्रं 10 वर्षसहस्राणि आयुः अनुपद्रवञ्च इति भवन्ति च अत्र दिव्यानाम् औषधीनां य प्रभावः स भवद्विधैः शक्यं सोढुम् अशक्यस्तु स्यात् सोढुमकृतामभिः औषधीनां प्रभावेन तिष्ठतान् स्वे च कर्मणि भवतां निखिलं श्रेयाः सर्वम् एव उपपत्स्यते वानप्रस्थैः गृहस्थैश्च प्रयेतैर्नियतात्मभिः शक्या औषधयो हि एताः सेवितुं विषयाभिजाः यास्तु क्षेत्रगुणैस्तेषां मध्यमेन च कर्मणा मृदुवीर्य तरास्तासां विधिर्ज्ञेया स एव तु पर्येष्टुं तां प्रयोक्तुं वा ये असमर्था सुखार्थिनः रसायनविधिस्तेषाम् अन्याः प्रशस्यते बल्यानां जीवनीयानां बृहुण्याश्च या 10 वयसस्थापनानां च खदिरस्यासनस्य च खर्जुराणां मधुकानां मुस्तानाम् उत्पलस्य च मृद्विकानां विडङ्गानां वचायाश्चित्रकस्य च शतावर्याः पयस्यायाः पिप्पल्या जोङ्गकस्य च रुद्धानागबलायाश्च द्वारदाया धवस्य च त्रिफलाकण्टकार्योश्च विदार्याश्चन्दनस्य च इक्षूणां शरमूलानां श्रीपर्ण्यास्तनिशस्य च रसा पृथक् पृथक् ग्राह्याः पलाशक्षार एव च एषान् फलोन्मितान् भागान् पयो गव्यं चतुर्गुणं 2 पात्रे तिलतैलस्य 2 च गव्यस्य सर्पिषाः तत्साध्यं सर्वम् एकत्र सुसिद्धं स्नेहमुद्धरेत् तत्र अमलकचूर्णानाम् अढकं शतभावितं स्वरसेन एव दातव्यं क्षोद्रस्य अभिनवस्य च शर्कराचूर्णपात्रं च प्रस्थमेकं प्रदापयेत् तुगाक्षीर्याः स पिप्पल्याः स्थाप्यं सम्मूर्छितं च तत् सुचौक्षे मार्तिके कुम्भे मासार्धं घृतभाविते मात्राम् अग्निस्मां तस्य तत् ऊर्ध्वं प्रयोजयेत् हेमताम्रप्रबालनाम अयसः स्फटिकस्य च मुक्ता वैदूर्यशङ्खानां चूर्णानां रजतस्य च प्रक्षिप्य 16 मात्रां विहाय यासमैथुनं जीर्णे च भुञ्जित षष्टिकं क्षीरसर्पिषा सर्वरोगप्रशमनं वृष्यम् आयुष्म् उत्तमं सत्त्वस्मृति शरीर अग्नि बुद्धि इन्द्रिय बलप्रदं परम ऊर्जस्करं चैव वर्णस्वरकरं तथा विषालक्ष्मी प्रशमनं सर्ववाचोगतप्रदं सिद्धार्थतां चाभिनवं वयश्र प्रजाप्रियत्वं च यशश्च लोके प्रयोज्यम् इच्छद्भिरिदं यथावत् रसायनं ब्राह्मम् उदारवीर्यम् इति इन्दुक्त रसायनम् अपरम् समर्थानाम् अरोगाणां धीमतां नियतात्मनां कुटिप्रवेशः क्षणीनां परिच्छदवतां हितः अतो अन्यथा तु ये तेषां सौर्यमारुतिको विधिः ततो श्रेष्ठतरः पूर्वविधिः स तु सुदुष्करः रसायनविधिभ्रंशाज्जायेरन व्याधयो यदि यथा स्वम् औषधं तेषां कार्यं मुक्त्वा रसायनम् सत्यवादिनं क्रोधं निवृत्तं मध्यमैथुनात् अहिंसकं मनायासं प्रशान्तं प्रियवादिनं जपशौचपरं धीरं दाननित्यं तपस्विनं देवगो ब्राह्मण आचार्य गुरुवृद्धार्चने रतम् आनृशंस्य परं नित्यं करुणवेदिनं समजागरणस्वप्नं नित्यं क्षीरघृताशिनं देशकालप्रमाणज्ञं युक्तिज्ञम् अनहङ्कृतं शस्ताचारमसङ्कीर्णम् अध्यात्मप्रवणेन्द्रियम् उपासितारं वृद्धानाम् आस्तिकानां जितात्मनां धर्मशास्त्रपरं विद्यात् नरं नित्यं रसायनम् गुणैः एतैः समुदितैः प्रयुङ्क्ते यो रसायनं रसायन गुणान् सर्वान् यथोक्तान् स समश्नुते इति आचाररसायन यथा स्थूलमभिनिर्वाह्य दोषात् शरीरमानसान् रसायन गुणैर्जन्तुर्युज्यते न कदाचन योगा हि आयुप्रकर्षार्था जरारोगनिबर्हणः मनश्शरीरशुद्धानां सिद्ध्यन्ति प्रयतात्मनां तदेतद् न भवेद्वाच्यं सर्वमेव हतात्मसु अरुजेभ्यो द्विजातिभ्यः शुश्रूषा येषु नास्ति च ये रसायन संयोगा वृश्ययोगाश्च ये मतः यच्चौषधं विकाराणां सर्वं तद्वैद्यसंश्रयं प्राणाचार्यं बुधस्तस्मात् धीमन्तं वेदपारगम् अश्विना इव देवेन्द्राः पूजयेततिशक्तिताः अश्विनौ देवभिषजौ यज्ञवाहाविति स्मृतौ यज्ञस्य हि शिरच्छिन्नं पुनस्ताभ्यां समाहितम्
प्रशीर्णादशनः पूष्णो नेत्रे नष्टे भगस्य च वज्रिणश्च भुजस्तम्भस्ताभ्यामेव चिकित्सितः चिकित्सितश्च शीतांशुर्गृहीतो राजयक्ष्मणा सोम अभि पतितश्चन्द्राः कृतस्ताभ्यां पुनः सुखी भार्गवश्च वनाकामी वृद्धासन् विकृतिं गतः वीतवर्णस्वरोपेताः कृतस्ताभ्यां पुनर्युवा एतश्चान्यैश्च बहुभिः कर्मभिर्भिषक् उत्तमौ बभूवतुर्भृशं पूज्या बिन्द्रादीनां महात्मनां ग्रहाः स्तोत्राणि मन्त्राणि तथा नाना हविषिञ्च च धूमाश्रपशवस्ताभ्यां प्रकल्प्यन्ते द्विजातिभिः प्रातश्च सोमं शक्रोऽश्विभ्यां सहाश्नुते सौत्रामन्याञ्च भगवान् अश्विभ्यां सह मोदते इन्द्राग्निं च अश्विनौ चैव स्तूयन्ते प्रायशो द्विजैः स्तूयन्ते वेदवाक्येषु न तथान्या हि देवताः अजरैः अमरैः तावद् बुधैः साधिपैर्ध्रुवैः पूज्येते प्रयतैरेवम् अश्विनौ भिषजाविति मृत्युव्याधिजरावशैर्दुःखप्रायैः सुखार्थिभिः किं पुनर्भिषजो मर्त्यैः पूज्या स्युर्नातिशक्तिताः शीलवात्मतिमान् युक्तो द्विजातिशास्त्रपारगाः प्राणिभिर्गुरुवत्पूज्याः प्राणाचार्य सहि स्मृतः विद्यासमाप्तौ भिषजो द्वितीया जातिरुच्यते अश्नुते वैद्यशब्दं हि न वैद्या पूर्वजन्मना विद्यासमाप्तौ बाह्य ब्राह्मं वा सत्त्वमार्षम् अथापि वा ध्रुवमाविशति ज्ञानास्तस्माद् वैद्यो द्विजा स्मृतः नाभिध्येयात् न च अक्रोशेद् अहितं न समाचरेन् प्राणाचार्यं बुधं कश्चिच्छायुरनित्वरं चिकित्सितस्तुं संश्रुत्य यो वा संश्रुत्य मानवाः न उपाकरोति वैद्याय नास्ति तस्य इह निष्कृतिः भिषगप्यातुरान् सर्वान् स्वसुतानीव यत्नवान् अबाधेभ्यो हि संरक्षेत् इच्छन् धर्मम् अनुत्तमं धर्मार्थं च अर्थकामार्थम् आयुर्वेदो महर्षिभिः प्रकाशितो धर्मपरैरिच्छद्भिः स्थानमक्षरम् नार्थार्थं नापि कामार्थम् अथ भूतदयां प्रति वर्तते यच्चिकित्सायां स सर्वम् अतिप्रवर्तते कुर्वते ये तु वृत्त्यर्थं चिकित्सापन्नविक्रयं ते हित्वा काञ्चनं राशिं पांशुराशिम् उपासते दारुणैः कृशमाणानां गदैर्वैवस्त्वक्षयं छित्त्वा वैवस्वतान् पाशान् जीवितं य प्रयच्छति धर्मार्थदाता सदृशस्तस्य न हि उपलभ्यते न हि जीवितानाद्धि दानम् अन्यद्विशिष्यते परोभूतदया धर्म इति मत्वा चिकित्सया वर्तते यः स सिद्धार्थाः सुखम् अत्यन्तमश्नुते तत्र श्लोकौ आयुर्वेदसमुत्थानं दिव्य औषधि विधिं शुभम् अमृताल्पान्तरगुणं सिद्धं रत्नरसायनं सिद्धेभ्यो ब्रह्मचारिभ्यो यद् उवाचामरेश्वराः आयुर्वेदसमुत्थाने तत्सर्वं सम्प्रकाशितम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते चिकित्सितस्थाने रसायन अध्याये आयुर्वेदसमुत्थानयो नाम रसायनपादश्चतुर्थः समाप्तश्च अयं रसायन अध्यायः आतुररक्षासूत्रम् कृत्याणां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तदनुमन्यतां नागा पिशाचगन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याघ्नन्तु तान् सदा पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तु निवासाश्च पान्तु त्वां ते नमस्कृताः पान्तु त्वन्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन्ते पर्जन्य अभिरक्षतु प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षु सूर्यदिशश्रोत्रे चन्द्रमा पातु ते मनः नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वाप्यायन्त्यापो रोमाणि औषधयस्तथा आकाशं खानिते पान्तु देहं तव वसुन्धरा वैश्वानरशिरः पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवौ एता देहे विशेषेण तव नित्या हि देवताः एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि स्वस्ति ते भगवान् ब्रह्मा स्वस्ति देवाश्च कुर्वतां स्वस्ति अग्निश्चैव वायुश्च स्वस्ति देवास इन्द्रगाः पितामहः कृता रक्षा स्वस्ति आयुर्वर्धतां तव ईतयस्ते प्रशाम्यन्तु सदा भवगतव्यथाः इति स्वाहा एतैर्वेदात्मकैर्मन्त्रैः कृत्या व्याधिविनाशनैः मयैव कृतरक्षस्त्वं दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। धन्यवाद।